नमो नमः सुहृदः। विगते त्रिंशदधिकशततमे पाठे अंह गतौ इत्यस्य धातोः इदितो रूपाणि निगदितानि। ततोऽग्रे अद्य गर्ह गल्ह कुत्सायाम् इत्यारभ्य यथाशक्यं केषाञ्चित् धातूनां रूपाणि उच्यन्ते। प्रथमः धातुः वर्तते गर्ह धातुः। कुत्सा अर्थात निंदायाम अर्थे निंदार्थक। अस्य रूपाणि अहम चिन्तयामि यद् लकाराणां वचनम् अनिवार्यं तु नास्ति, यतोहि सर्वे जानन्ति एव लकाराणां क्रमः लट् लेट् लोट् लिट् लेट् लोट् लङ् विधिलिङ् आशीर्लिङ् लुङ् लृङ्। तर्हि पुनः पुनः सर्वेषु धातुषु एतेषां सर्वेषां लकाराणां कथने समयः अपयाति। अतः समयरक्षणार्थं केवलं तेनैव क्रमेण एकैकं रूपं वक्तव्यं। यत्र धातुः प्रचुर प्रयोग विषयः तत्र सर्वाणि रूपाणि प्रतिलकारं वक्तव्यानि। तथैव क्रियते। गर्ह धातोः रूपाणि गर्हते, जगर्हे, गर्हिता, गर्हिष्यते, गर्हताम्, अगर्हत, गर्हेत, गर्हिषीष्ट, अगर्हिष्ट, अगर्हिष्यत। तथैव गल्ह धातोः तत्र रेफः वर्तते, अत्र रेफस्य स्थाने लकारः वर्तते उपधायां। गल्हते, जगल्हे, गल्हिता, गल्हिष्यते, गल्हताम्, अगल्हत, गल्हेत, गल्हिषीष्ट, अगल्हिष्ट, अगल्हिष्यत। अत्र ग्रन्थे जगर्हे जगल्हे इति लिटि एकैकं रूपम् उक्तम् अस्ति। अग्रे बर्ह बल्ह प्राधान्ये द्वौ धातु वर्तेते प्राधान्ये अर्थे। एकः बर्ह धातुः अपरः बल्ह धातुः। अनयोः रूपाणि सहैव उच्यन्ते। बर्हते बल्हते, बबर्हे बबल्हे, बर्हिता बल्हिता, बर्हिष्यते बल्हिष्यते, बर्हताम् बल्हताम्, अबर्हत अबल्हत, बर्हेत बल्हेत, बर्हिषीष्ट बल्हिषीष्ट, अबर्हिष्ट अबल्हिष्ट, अबर्हिष्यत अबल्हिष्यत। एवं ओष्ठ्यादि एतौ धातु वकारादि वर्तते। ओष्ठ्यादि बकारादि पवर्ग तृतीयादि। ओष्ठ्यः पवर्गः, तस्य तृतीयः बकारः। अतः एतौ धातु बकारादि वर्तते बर्ह बल्ह इति रूपेण। अग्रे यौ धातु स्तः तौ वकारादि स्तः दन्त्योष्ठ्यादि। वर्ह वल्ह परिभाषण हिंसाच्छादनेषु। परिभाषणे अर्थे, हिंसायाम अर्थे, आच्छादने च अर्थे एतौ द्वौ धातु वर्तेते। रूपाणि सहैव द्वयोः उच्यन्ते। वर्हते वल्हते, ववर्हे ववल्हे, वर्हिता वल्हिता, वर्हिष्यते वल्हिष्यते, वर्हताम् वल्हताम्, अवर्हत अवर्हत अवल्हत, वर्हेत वल्हेत, वर्हिषीष्ट वल्हिषीष्ट, अवर्हिष्ट अवल्हिष्ट, अवर्हिष्यत अवल्हिष्यत। दन्त्योष्ठ्यादि एतौ धातु दन्त्योष्ठ्यादि अर्थात
वकारादि वर्तेते वकारस्य दन्तोष्ठम इत्युक्ते केचित्तु पूर्वयोर दन्त्योष्ठ्यादिताम अनयोः ओष्ठ्यादिताम चाहुः केषाञ्चित् आचार्याणां मतेन बकार वकारयोः वैपरीत्यं वर्तते अर्थात पूर्वौ यौ धातु उक्तौ बर्ह बल्ह अत्र ओष्ठ्यादित्वेन तौ केषाञ्चित् आचार्याणां मतेन वर्ह वल्ह इत्येवं रूपेण वर्तेते प्राधान्ये अर्थे अन्यो यौ धातु अत्र उक्तौ दन्त्योष्ठ्यादितया वर्ह वल्ह परिभाषण हिंसाच्छादनेषु तौ अन्येषाम् आचार्याणां केषाञ्चिन् मतेन बर्ह बल्ह इत्येवं रूपेण वर्तते अत्र यौ पूर्वौ ओष्ठ्यादि उक्तौ तौ केषाञ्चित् मतेन दन्त्योष्ठ्यादि वर्तेते अत्र यौ परौ दन्त्योष्ठ्यादितया उक्तौ तौ अन्येषां मतेन केषाञ्चित् कथं वर्तेते ओष्ठ्यादितया वर्तेते वैपरीत्यम् अस्ति बकार वकारयोः क्रमः भिन्नः अस्ति मतभेदे अवगतम् अत्र उक्तौ बर्ह बल्ह प्राधान्ये अन्येषां मतेन वर्ह वल्ह प्राधान्ये अत्र उक्तौ वर्ह वल्ह परिभाषण हिंसाच्छादनेषु अन्येषां मतेन बर्ह बल्ह परिभाषण हिंसाच्छादनेषु एवं अग्रे धातुः अस्ति प्लीह गतौ अयम् इदुपधः वर्तते अन्त्यः वर्णः हकारः तत्पूर्ववर्ती इकारः लघुपधः अतः अस्य गुणो भविष्यति प्लेहते पिप्लीहे प्लेहिता प्लेहिष्यते प्लेहताम अप्लेहत प्लेहेत प्लेहिशिष्ट अप्लेहिष्ट अप्लेहिष्यत प्ले इति आंग्ल भाषायाः शब्दः अपि आगतः क्रीडनं भवति आंग्ल भाषायां प्ले इति तत्रापि गतिर्भवत्येव गतिं विना तु क्रीडनं न भवति शतरञ्जे भवति तत्रापि हस्तस्य अंगुल्यादेः गतिस्तु भवत्येव सम्पूर्णस्य देहस्य न भवति अग्रे वेहरी जेहरी बाहरी प्रयत्ने प्रयत्ने अर्थे एते त्रयः धातवः सन्ति तत्र वेह धातुः वकः दन्त्योष्ठ्यादि वकारादि अन्त्यः यः बाह धातुः सः ओष्ठ्यादि बकारादि रूपाणि वेह धातोः वेहते विवेहे वेहिता वेहिष्यते वेहताम अवेहत वेहेत वेहिशिष्ट अवेहिष्ट अवेहिष्यत जेह धातोः जेहते जिजेहे जेहिता जेहिष्यते जेहताम अजेहत जेहेत जेहिशिष्ट अजेहिष्ट अजेहिष्यत बाह धातोः बाहते बबाहे बाहिता बाहिष्यते बाहताम अबाहत बाहेत बाहिशिष्ट अबाहिष्ट अबाहिष्यत आद्यो दन्त्योष्ठ्यादि वेह धातु वकारादि अन्त्यः केवलोष्ठ्यादि अन्त्यः बाह धातु केवलोष्ठ्यादि अर्थात बकारादि उभौ अपि ओष्ठ्यादि इत्येके केचन आचार्याः वदन्ति यत् उभौ अर्थात वेह धातुः अपि बाह धातुः अपि उभावपि ओष्ठ्यादि एव वर्तेते अत्र प्रथमः वेह दन्त्योष्ठ्यादि उक्तः सः अपि अन्येषां मतेन बकारादिः अस्ति ओष्ठ्यादिरेव
दन्त्योष्ठ्यादि इत्यपरे अन्ये वदन्ति द्वावपि एतौ धातु दन्त्योष्ठ्यादि वकारादि वर्तेते एवं मतभेदो वर्तते। जेहतिर गत्यर्थोपि जेह धातु प्रयत्ने अर्थे तु वर्तते एव गतौ अर्थे अर्थे अपि वर्तते अर्थद्वयम् आगतम्। ववाहे लिटि एकम रूपम वेह धातु उक्तम नहीं बाह धातु बाह धातु रूपम अस्ति बबाहे वेह वेह धातुस्तु विवेहे इति भवति बाह धातोः लिटि बबाहे इति भवति। द्राह्रि निद्राक्षये निद्रायाः क्षयः निद्राक्षयः निद्राभंगे द्राह धातुः वर्तते निक्षेपे इत्येके अपरे वदन्ति अयं धातुः निक्षेपे अर्थे वर्तते। भवतु रूपाणि द्राहते दद्राहे द्राहिता द्राहिष्यते द्राहताम अद्राहत द्राहेत द्राहिशिष्ट अद्राहिष्ट अद्राहिष्यत। काश्री दीप्तौ अयं तालव्य षकारान्तः वर्तते कारस्तु इत अस्ति तस्य लोपो भवति काश धातुः वर्तते दीप्तौ प्रकाशे अर्थे वर्तते प्रकाशः अस्मादेव धातोः प्र इत्युपसर्ग पूर्वकस्य काश धातोः रूपः प्रकाशः विकाशः संकाशः उपकाशः अधिकाशः अवकाशः एवं सुंदरम। काश धातोः रूपाणि काशते चकाशे अस्य भवति चकाशे पूर्वम यह गतः काश्री कुत्सायां शब्द कुत्सायां तस्य भवति कासांचक्रे सह दन्त्य सकारान्तः तस्मात् लिटि आम भवति कास् प्रत्ययादाम मंत्रे लिटि अयं तालव्य षकारान्तः अस्मात् आम न भवति अतः अस्य रूपं भवति लिटि चकाशे। काशिता काशिष्यते काशताम अकाशत काशेत काशिशिष्ट अकाशिष्ट अकाशिष्यत। काशी काशिका काशिकी एतादृशाः शब्दाः ये सन्ति तेषां मूलम् अयमेव धातुः काश धातुः। ऊह वितर्के वितर्के अर्थे तर्क पूर्वकम यह अर्थ निर्णयः क्रियते एवं अस्ति वा विचार्य तर्केण सह बुद्ध्या यह अर्थ निर्णयः क्रियते सः भवति वितर्कः तस्मिन् अर्थे ऊह धातुः अस्ति। ऊहः ऊहः खल्वपि महाभाष्ये व्याकरणाध्ययन प्रयोजने ऊहः खल्वपि न खलु सर्वैर्लिङ्गैर् न च सर्वाभिर्विभक्तिभिर्वेदे मंत्राः निगदिताः ते खलु अवश्यं यज्ञगतेन पुरुषेण यथायथं विपरिणमयितव्याः तान् नावैयाकरणः शक्नोति यथायथं विपरिणमयितुं तस्मात् ऊहार्थं व्याकरणम् अवश्यम् अध्येयम् याज्ञिकैः विशेष रूपेण अध्येतव्यम् अन्यथा अशुद्धोच्चारणं भवेत् विभक्ति विपरिणामः कर्तुं सामर्थ्यं नोत्पद्येत तत्र विभक्तयः विपरिणमनीयाः भवन्ति। उदाहरण पूर्वकं तत्र उक्तमस्ति रूपाणि भवन्ति अस्य धातोः ऊहते लिटि अत्र आम प्रत्ययो भवति ऊहाञ्चक्रे यतो हि धातुरयम् इजादिः गुरुमान् वर्तते अतः इजादेश्च गुरुमतो नृच्छः इति सूत्रेण लिटि परे आम प्रत्ययो भवति आमः इति लिटो लुकि क्रेचानुप्रयुज्यते लिटि इति क्रियलिट् भूलिट् अश्लिट् इत्येतेषाम् अनुप्रयोगे ऊहाञ्चक्रे ऊहां बभूव ऊहामास
इति रूपाणि भवन्ति। अग्रे ऊहिता, ऊहिष्यते, ऊहताम्, औहत लङि आडागमे आटश्च इति वृद्धौ आकारस्य उकारस्य च वृद्धिः औकारो भवति, अतः रूपं भवति औहत। ऊहेत, उहिशिष्ट, औहिष्ट, औहिष्यत। अग्रे गाहु विलोडने, विलोडनं भवति, मंथनम्, आलोडनं, तत्र वर्तते उदित गाह धातुः, अन्त्यः यः दीर्घः ऊकारः तस्य इत् संज्ञा अस्ति, अतः अयं धातुः उदित वर्तते। उदित्वस्य फलं जानन्ति भवन्तः किमस्ति? इड् विकल्पः, सूत्रमस्ति स्वरति सूति सूयति धूयुदितो वा। अनेन सूत्रेण ये धातवः उदितः सन्ति तेभ्यः परस्य वलादेः आर्धधातुकस्य इडागमो भवति विकल्पेन, अतः वलाद्यार्धातुक विषये रूपद्वयं भवति। रूपाणि अयं धातुः प्रयोग बहुलः, अवगाहनं भवति, नद्यां स्नानं, नदीं प्रविश्य जले अवगाहन्ते जनाः, गंगायाम् अवगाहनं कुर्वन्ति, अवगाहन्ते। अभिज्ञान शाकुन्तलम् अधीतम् अस्ति चेत् स्मर्यतां पद्यं यत्र धातोः अस्य प्रयोगः कृतो वर्तते, प्रथमे एव अंके वर्तते, स्मर्यते नहीं? गाहन्तां महिषा निपान सलिलम् शृङ्गैर्मुहुस्ताडितं छायाबद्धकदम्बकं मृगकुलं रोमन्थमाभ्यस्यतु। राजा आखेट क्रीडां कुर्वन् वने विचरति। यदा आश्रमः सन्निकटो भवति तदा सारथिम् आदिशति, रथं स्थापय मम यद्धनुः हस्ते वर्तते तद् गृहाण, इदानीम् आखेटात् विरमामः, यतो हि आश्रम प्रदेशः समीपस्थः प्रतिभाति। अतः अस्माकम् आखेट भयाभावात् एते ये वन्य पशवः ये सन्ति ते स्वाभाविक क्रीडां कुर्वन्तु। तो पशूनां या स्वाभाविकी क्रीडा सा अति रुचिरतया पद्येऽस्मिन् कविकुलगुरुणा वर्णिता। गाहन्तां महिषाः निपानसलिलं शृङ्गैः मुहुः ताडितं। महिषाणां प्रकृतिः भवति, स्वभावो भवति यत् तडागे प्रविशन्ति, तत्र प्रविश्य तडाग तटं शृङ्गाभ्याम् उत्खनन्ति, आह्लादपूर्वकं क्रीडां कुर्वन्तः शृङ्गाभ्यां तटं खनन्ति, पुनः पुनः जले अवगाहन्ते। गाहन्तां महिषाः निपान सलिलं, निपानस्य तडागस्य सलिलं गाहन्तां शृङ्गैः मुहुस्ताडितं, बारंबारं स्वकीयैः शृङ्गैः ताडितं तटं ताडितं जलं तत्र अवगाहनं कुर्वन्तु। छायाबद्ध कदम्बकं मृगकुलं रोमन्थमभ्यस्यतु। मृगाः वृक्षस्य छायायाम्
अधः उपविष्टाः सुखम चर्वित चर्वणम कुर्वन्तु समूह रूपेण उपविष्टाः सन्तः भयाभावात् आखेट क्रीडायां प्रचलितायां तु भीताः सन्तः पलायन्ते जन्तवः यदा वयम् आखेटात् विरमामः तदा भयाभावात् ते आश्रम मृगाः स्वच्छन्दं विश्रवधाः सन्तः विश्वस्ताः सन्तः अत्र न कोऽपि मां हन्ता इति विचारेण एकस्मिन् स्थाने समूह रूपेण उपविष्टाः सर्वे मृगाः रोमन्थं कुर्वन्तु। एवमेव अयं धातुः प्रयोग बहुलः वर्तते अतः अस्य धातोः रूपाणि वक्तव्यानि लटि गाहते गाहेते गाहन्ते गाहसे गाहेथे गाहध्वे गाहे गाहावहे गाहामहे। लिटि धातुर्द्वित्वे कृते गाह गाह पूर्वस्य अभ्यास संज्ञायां गा गाह आकारस्य ह्रस्वः इति ह्रस्वे ग गाह गकारस्य कुहोश्चुः इति चुत्वे जगाह तस्य स्थाने एष आदेशे जगाहे सम्मेलने जगाहे प्रथम पुरुषे रूपाणि भवन्ति जगाहे जगाहाते जगाहिरे मध्यम पुरुषैक वचने था सह से इति आदेशे जगाह से इति वलादिः आर्धातुकः अस्ति सकारः वर्तते वल से इति वलादिः लिट् च इति लिडादेशस्तिङ् आर्धातुक संज्ञा स्यात् आर्धातुक संज्ञको भवति अतः से इत्यस्य इडागमः नित्यं प्राप्तः आर्धातुकस्य वलादेः इत्यनेन तम नित्यम इडागमं बाधित्वा स्वरतिसु तिसु यति धूयूदितो वा इति सूत्रेण उदित्वात् इति विकल्पो भवति। इडागम पक्षे जगाह ईसे इकारात् परस्य से प्रत्ययावयवस्य सकारस्य आदेश प्रत्ययो इति मूर्धन्यादेशे जगाहिषे इति एकं रूपम् इड भावे किम रूपं भविष्यति जगाह से इति वर्तते जगाह से हकारस्य होढः इति ढत्वं भविष्यति जगाढ जगाढ से ढकारः अस्ति झष जगाढ जातः झषन्तः तर्हि किं भविष्यति एकाचो बशो भष झषन्तस्य ध्वोः सकारः परः वर्तते तो से इत्यवयवस्य सकारस्य परत्वात् तस्मिन् परतः झषन्तस्य जगाह इत्यस्य यह बश गकारः तस्य स्थाने भष वर्ग चतुर्थः भवति घकारः गकारस्य घकारादेशो भवति रूपं किं जातं ज घाढ से षढोः कः सि इति सूत्रेण सकारे परे किं भवति षकारस्य ढकारस्य च भवति ककारादेशः अत्र अस्ति ढकारः तस्य ढकारस्य स्थाने ककारादेशे कृते किं रूपं जातं जघाक से ककारात् परः यः से इति प्रत्ययावयवः सकारः तस्य मूर्धन्यादेशः मूर्धन्यादेशे कृते ककारस्य अशकारस्य योगे क्ष इति रूपं भवति तर्हि किं रूपं सिद्धं जघाक्षे तद रूपम् उल्लिखितं वर्तते अत्र ग्रन्थे जगाहिषे जघाक्षे इति रूपद्वयं सर्वत्र इड विषये रूपद्वयं भविष्यति मध्यम पुरुष द्विवचने जगाहाथे अत्र इतः प्रसंगो नास्ति मध्यम पुरुष बहुवचने प्रत्ययः अस्ति ध्वं तस्य एत्वे
किम रूपम भवति जगाह द्वे इडागम पक्षे तु जगाहिद्वे इति रूपम इडागमा भावे रूपम भविष्यति किम जघाढ्वे कथम जगाह द्वे इति वर्तते हकारस्य ओढः इति ढत्वम जगाढ द्वे एकाचो बशो भष झषन्तस्य ध्वोः ध्व प्रत्यय ध्वम प्रत्यय परो वर्तते तस्मिन् परे भष भावेन गकारस्य घकारो भवति ज घाढ द्वे ढकारस्य योगे धकारस्य तवर्गस्य ष्टुत्वं भवति ष्टुत्वे कृते रूपं भवति जघाढ ढ्वे अत्र अग्रे सूत्रमस्ति उच्यमानमेव सम्प्रत्येव ढो ढे लोपः सूत्रेऽस्मिन् त्रीणि पदानि सन्ति ढः इति षष्ठ्येकवचनं ढे सप्तम्येकवचनं लोपः प्रथमैकवचनं लोपो भवति कस्य लोपः ढः ढकारस्य लोपो भवति कदा भवति ढे परे सति ढे परे ढकारस्य लोपो भवति अर्थात द्वौ ढकारौ सह न तिष्ठतः तत्र पूर्वस्य लोपो भवति अत्र ढकारद्वयं वर्तते ज घाढ द्वे इति द्वे इति ढकारे परे पूर्वस्य गाढ इति ढकारस्य लोपः क्रियताम् ढकार लोपे किं रूपं जातं जघाढ्वे एवं प्रकारेण मध्यम पुरुष बहुवचने रूपद्वयं सिद्धं जगाहिद्वे जघाढ्वे उत्तम पुरुषे त्रिषु वचनेषु जगाहे क्या किम हाँ इडाग ढत्वं विकल्पे न भवति जगाहिद्वे इत्यत्र ढत्वं विकल्पे न भवति इणः शीध्वं लुङ् लिटां धोङ्गात् इति प्राप्तं नित्यं ढत्वं बाधित्वा विभाषेटः इणः परो य इट् इन वर्तते हकारः तस्मात् परः इट् इकारः तस्मात् परस्य ध्वमः धकारस्य लिटः धकारस्य ढत्वं भवति विकल्पेन ढत्व पक्षे जगाहिड्वे ढत्वा भावे जगाहिद्वे एवं इडागम पक्षे रूपद्वयम् इडागमा भावे जघाढ्वे इत्येवं प्रकारेण मध्यम पुरुष बहुवचने रूपत्रयं सिद्धं त्रीणि रूपाणि सिद्धानि उत्तम पुरुषे एक वचने जगाहे द्विवचने इट पक्षे जगाहि वहे इड भावे जगाहो वहे बहुवचने इट पक्षे जगाहि महे इड भावे जगाह महे एवं च लिटि सर्वाणि रूपाणि साधितानि एक बारं सर्वाणि रूपाणि वक्तव्यानि जगाहे जगाहाते जगाहिरे जगाहिषे जगाक्षे जगाहाथे जगाहिड्वे जगाहिद्वे जघाढ्वे जगाहे जगाहि वहे जगाह वहे जगाहि महे जगाह महे भवतु एतावती एव पाठविरामः। ओम शांति शांति शांति।